अथ 13 सर्गः। अतदर्हम् महाराजम् शयानमतथोचितम् ययातिमिव पुण्याम् ते देवलोकात् परिच्युतम् अनर्थरूपा सिद्धार्था ह्यभीता भयदर्शिनी पुनराकारयामास तमेव वरमङ्गना त्वम् कथसे महाराज सत्यवादी दृढव्रतः मम चेदम् वरम् कस्माद्विधारयितुमिच्छसि एवमुक्तस्तु कैकेय्या राजा दशरथस्तदा प्रत्युवाच ततः क्रुद्धो मुहूर्तम् विह्वलन्निव मृते मयि गते रामे वनम् मनुजपुङ्गवे हन्ता नार्ये ममामित्रे सकामा सुखिनी भव स्वर्गेऽपि खलु रामस्य कुशलम् दैवतैरहम् प्रत्यादेशादभिहितम् धारयिष्ये कथम् बत कैकेय्याः प्रियकामेन रामः प्रव्राजितो वनम् यदि सत्यम् ब्रवीम्येतत्तदसत्यम् भविष्यति अपुत्रेण मया पुत्रः श्रमेण महता महान् रामो लब्धो महातेजः स कथम् त्यज्यते मया शूरश्च कृतविद्यश्च जितक्रोधः क्षमापरः कथम् कमलपत्राक्षो मया रामो विवास्यते कथमिन्दीवरश्यामम् दीर्घबाहुम् महाबलम् अभिराममहम् रामम् स्थापयिष्यामि दण्डकान् सुखानामुचितस्यैव दुःखैरनुचितस्य च दुःखम् नामानुपश्येयम् कथम् रामस्य धीमतः यदि दुःखमकृत्वा तु मम सङ्क्रमणम् भवेत् अदुःखार्हस्य रामस्य ततः सुखमवाप्नुयाम् नृशंसे पापसङ्कल्पे रामम् सत्यपराक्रमम् किम् विप्रियेण कैकेयि प्रियम् योजयसे मम अकीर्तिरतुलालोके ध्रुवम् परिभविष्यति तथा विलपतस्तस्य परिभ्रमितचेतसः अस्तमभ्यागमत्सूर्यो रजनी चाभ्यवर्तत सा त्रियामा तदार्तस्य चन्द्रमण्डलमण्डिता राज्ञो विलपमानस्य न व्यभासत शर्वरी सदैवोष्णम् विनिश्वस्य वृद्धो दशरथो नृपः विललापार्तवद्दुःखम् गगनासक्तलोचनः न प्रभातम् त्वयेच्छामि निशे नक्षत्रभूषिते क्रियताम् मे दया भद्रे मयायम् रचितोऽञ्जलिः अथवा गम्यताम् शीघ्रम् नाहमिच्छामि निर्घृणाम् नृशंसाम् कैकेयीम् द्रष्टुम् यत्कृते व्यसनम् मम एवमुक्त्वा ततो राजा कैकेयीम् संयताञ्जलिः प्रसादयामास पुनः कैकेयीम् राजधर्मवित् साधुवृत्तस्य दीनस्य त्वद्गतस्य गतायुषः प्रसादः क्रियताम् भद्रे देवि राज्ञो विशेषतः शून्येन खलु शुश्रोणिमयेदम् समुदाहृतम् कुरु साधु प्रसादम् मे बाले सहृदयाह्यसि प्रसीद देवि रामो मे त्वद्दत्तम् राज्यमव्ययम् लभतामसि तापाङ्गे यशः परमवाप्स्यसि मम रामस्य लोकस्य गुरूणाम् भरतस्य च प्रियमेतद्गुरुः श्रोणि कुरु चारुमुखे क्षणे विशुद्धभावस्य हि दुष्टभावादीनस्य ताम्राश्रुकलस्य राज्ञः श्रुत्वा विचित्रम् करुणम् विलापम् भर्तुर्नृशंसा न चकारवाक्यम् ततः स राजा पुनरेव मूर्छितः प्रियामतुष्टाम् प्रतिकूलभाषिणीम् समीक्ष्य पुत्रस्य विवासनम् प्रतीक्षितौ विसंज्ञो निपपात दुःखितः इतीव राज्ञो व्यथितस्य सा निशा जगामघोरम् श्वसतो मनस्विनः विबोध्यमानः प्रतिबोधनम् तदा निवारयामास स राजसत्तमः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 13 सर्गः।